अथ त्रिंशत् सर्गः। अथ तौ देशकालज्ञौ राजपुत्रावरिन्दमौ देशे काले च वाक्यज्ञौ अब्रूतां कौशिकं वचः। भगवन् श्रोतुमिच्छावः यस्मिन् काले निशाचरौ संरक्षणीयौ तौ ब्रह्मन् नातिवर्ते तत्क्षणं। एवं ब्रुवाणौ काकुत्स्थौ त्वरमाणौ युयुत्सया सर्वे ते मुनयः प्रीताः प्रशशं सुनृपात्मजौ। अद्य प्रभृति षड्रात्रं रक्षतं राघवं युवां दीक्षां गतो ह्येष मुनिः मौनित्वं च गमिष्यति। तौ तु तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रौ षडहोरात्रम् तपोवनमरक्षताम्। उपासां चक्रतुर्वीरौ यत्तौ परमधन्विनौ ररक्षतुर्मुनिवरम् विश्वामित्रमरिन्दमौ। अथ काले गते तस्मिन् षष्ठे हनि समागते सौमित्रिमब्रवीद्रामो यत्तो भवसमाहितः। रामस्यैवं ब्रुवाणस्य त्वरितस्य युयुत्सया प्रज्ज्वालततो वेदिः सोपाध्याय पुरोहिता। सदर्भचमसस्रुक्का ससमित्कुसुमोच्चया विश्वामित्रेण सहिता वेदिर्जज्ज्वालसर्त्विजा। मन्त्रवच्च यथा न्यायम् यज्ञोऽसौ संप्रवर्तते आकाशे च महान् शब्दः प्रादुरासीद्भयानकः।
यथा प्रावृषि निर्गतः तथा मायां विकुर्वाणौ राक्षसावभ्यधावताम्। मारीचश्च सुबाहुश्च तयोरनुचराश्च ये आगम्य भीमसंकाशाः रुधिरौघमवासृजन्। सा तेन रुधिरौघेण वेदिर्जज्ज्वालमण्डिता सहसाभिद्रुतो रामः तानपश्यत्ततो दिवि। तावापतं तौ सहसा दृष्ट्वा राजीवलोचनः लक्ष्मणं त्वभिसंप्रेक्ष्य रामो वचनमब्रवीत्। पश्य लक्ष्मण दुर्वृत्तान् राक्षसान् पिशिताशनान् मानवास्त्रसमाधूतान् अनिलेन यथा घनान्। मानवं परमोदारं अस्त्रं परमभास्वरं चिक्षेप परमक्रुद्धो मारीचोरसि राघवः। सतेन परमास्त्रेण मानवेन समाहितः सम्पूर्णं योजनशतम् क्षिप्तसागर संप्लवे। विचेतसं विघूर्णं तं शीतेषु बलताडितं निरस्तं दृश्यमारीचम् रामो लक्ष्मणमब्रवीत्। पश्य लक्ष्मण शीतेषु मानवं धर्मसंहितं मोहयित्वा नयत्येनम् न च प्राणैर्व्ययुज्यत। इमानपि वधिष्यामि निर्घृणान् दुष्टचारिणः राक्षसान् पापकर्मस्थान् यज्ञघ्नान् रुधिराशनान्। संगृह्यास्त्रं ततो रामो दिव्यमाग्नेयमद्भुतं
बाहूरसि चिक्षेप सविद्धः प्राप तद्भुवि। शेषान् वायव्यमादाय निजघान महायशाः राघवः परमोदारो मुनीनां मुदमावहन्। सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजये पुरा। अथ यज्ञे समाप्ति तु विश्वामित्रो महामुनिः निरीतिकादिशो दृष्ट्वा काकुतमिदमब्रवीत्। कृतार्थोऽस्मि महाबाहो कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यं कृतं राम महायशः। इत्याशे श्रीमद् रामायणे वाल्मीकीय आदि काव्ये बालकांडे त्रिंशत् सर्गः।